भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च सर्वस्यवस्ताणुः भूतानिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः प्रमेयो ऋषिकेशः पद्मनाभवरप्रभो विश्वकर्मा मुनस्वष्टा सविष्टस्त्रविदो ध्रुवः ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधव मधुसूदनः सुरेश शरण शर्मा विश्वरेता प्रजापः संवत्सरिको व्याळः प्रत्य सर्वदर्शनः वसुर्वसुम्ना सत्यः समात्मा संहितः समहामोघ पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः विष्णुर्महद्भूतं पृथग्भूत्याननेकषः त्रिलोकान् व्याप्ता भूतात्मा भुक्ते विश्वभुग्वयः विश्वेश्वरमजं देवं जगत्प्रभुमव्यं भवन्ति ये पुष्कराक्षन्मते यान्ति पराभवम् अर्जुनोवाच श्रीभगवानुवाच स्तुतयेव न संशयो नमयेति वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतिवासोऽसि वासुदेव नमोऽस्तुते पार्वत्युवाच ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यो रामनाम वरानने श्रीराम नाम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यो रामनाम वरानने श्रीराम नाम वराननम ओं नमैति ब्रह्मोवाच आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितिकनेकपद्मनेत्रं भूत्ये भवेन्न भङ्गभुजङ्गशयाङ्गनायाः बाह्वान्तरे मुरचितश्रितकौस्तुभेय हारावळीव हरनीलमय्या भवाति कामप्रदा भगवतोऽति कटाक्षमाला कल्याणमावहतु मे कमलालयायाः ओम नमः शिवाय ओम नमः शिवाय भीमविक्रमं प्रभुं विचित्रपाण्डवप्रियं काशिकापुरादिनाथकालभैरवं भजे। ॐ नमः शिवाय। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं सितं समस्तलोकविग्रहं निक्विणन्मनोज्ञहेम किङ्किणीलसत्तटिं काशिकापुरादिनाथकालभैरवं भजे। ॐ नमः शिवाय। मनसि वसतु मम नित्यं मम गुरुदेव मम गुरुदेव मम
విభుత వినుత పద పద్మ విభుత వినుత పద పద్మ మమ తాపమ గురుదేవ మమ పాపమ గురుదేవ మమ తాపమ గురుదేవ మమ పాపమ గురుదేవ భుజగశయన భవ మదన జనక మమ జనన మరణ భయహారి జనన మరణ భయహారి మమ నాపమ